ॐ श्री परमात्मने नमः। अथ एकादशोऽध्यायः। विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्तयोक्तं वचस्तेन मोहोऽयं विगतो मम। भवाप्ययैः भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्रक्ष महाम्यमपि चाव्ययम्। एवमेतद्यथात्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमा। मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथः सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून् यद्द्रष्टुपूर्वाणि पश्याश्चर्याणि भारत। इहैकस्तं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा। दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं। दिवि सूर्यसहस्रस्य भवेद्युगपद्युतिता यदि भा सदृशी शास्तात् भायस्तस्य महात्मनः। तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकधा उपश्यत्येव देवस्य शरीरे पाण्डवस्तदा। ततः स विस्मयाविष्टः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणामीशं कमलासनस्थं ऋषींश्च सर्वानुरागान्तदिव्यम् अनेकबाहुदूरः वक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनस्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा। किरीटिनं गदिनं चक्रिणं च तेजोशंशुं सर्वतो दीप्तिमन्तं पश्यामि त्वां दरीनिक्षं समन्तात् दीप्तानलोकान् द्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यम्। त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतः धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। अनादिमध्यान्तमनन्तवीर्यं
अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावापृथिव्योरिमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वा तुष्टं रूपमग्नं त्ववेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसन्ना विशन्ति केचिद्भीताः प्रणञ्जलि गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिः सिद्धसङ्गाः स्तुन्वन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवे ये ससाध्याः विश्वेश्विनो मरुतश्चेमपाश्च गन्धर्वयक्षासुरसिद्धसंज्ञाः वीक्षन्ते त्वां विस्तताश्चैव सर्वे रूपं महत्ते बभूवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदृष्टं करालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहम् नभः स्पृशुं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्टा हि त्वां प्रव्यथितान्तरात्मा द्युतिं न विद्यामि मिशमं च विष्णो द्रष्टां करालानि च ते मुखानि द्वष्ट्वैव कालानलसन्निभानि दिशो न जाने न लाभ च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणः सूतपुत्रस्तथायै सहास्मस्मियैवरपि योधमुख्यैः वक्त्राणि ते त्वरमात्रा विशन्ति द्रष्टा करालानि भयानकानि केचिद्विलग्ना दशानान्तरेषु सदृश्यति चूर्णितैरत्ममाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रवेवाभिमुखा द्रवन्ति तथा तवामि नरालेकवीराः विशन्ति वक्त्राणमभिबीजमैलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्निरक्तिः तेजोभिरापूर्णः जगत्समग्रम् भासस्तवेग्राः प्रतवन्ति विष्णो आख्याहि मे को भवानुग्ररूपः नमोऽस्तु ते देववरः प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकः क्षयः कृत्प्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रवृत्तिकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम्
मयैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतास्त्वं जहिमा व्यधिष्ठः युध्यस्व ज्योतिषि रणे सम्पन्नान्। सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपनः किरीटी नमस्कृत्वा भूय एवाय कृष्णं सगद्गजं भीतभीतः प्रणम्य। अर्जुन उवाच स्थाने ऋषिकेशः तव प्रकीर्त्या जगत्प्रहृत्यानुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्क्यन्ति च सिद्धसङ्गाः कस्माच्च तेन न मे स्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्णे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमाविदेवं पुरुषः पुरुणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया वत्तं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादश्च पुष्टनुस्ते नमोऽस्तु ते सर्वत्र एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखोति मत्वा प्रसभं यद्भक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमान्तवेदं मया प्रमादात् प्रयणेव पापी यच्चावहात्तमसक्ततोऽसि विहाय शायसानः भोजनेषु एको भवाप्यच्युतः तत्समक्षं तत्क्षमाये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वस्य मोक्षस्याधिकः कुतोऽन्यः लोकत्रयेभ्यः प्रतिमक्षभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादे त्वामहीशमीड्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायायसि देवसोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रतप्तिता मनो मे तदेव मे दर्शयन् देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शतमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन द्रष्टुपूर्वं
न वेदयज्ञाध्ययनैव दान्यैः न च क्रियाभिर्न तपोभिरुग्नैः एवं रूपः शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमीद्युमेदम् व्यपेतभिः प्रीतमानाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। संजय उवाच इत्यार्जुनवासुदेवस्तयोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुः महात्मा। अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संस्मृतः सचेतः प्रकृतिं गतः। श्रीभगवानुवाच सुदृश्यमिदं रूपं दृष्टवानसि यन्मम देवा आप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन चेज्जया शक्य एवं विधो दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्यः अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। मत्सर्वकर्मसु परमः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः मामेति पाण्डव। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम 11 अध्यायः।